అందరికీ నమస్కారం. శ్రీమాత్రే నమః. వారాహిదేవి నవరాత్రులలో భాగంగా ఈరోజు 7వ రోజు పూజ చేసుకోవడం జరిగింది. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే అగజానన పద్మార్కం గజానన మహర్నిశం అనేకదంతం భక్తానాం ఏకదంతముపాస్మహే. ఓం దీపత్వం బ్రహ్మరూపోऽसि జ్యోతిషాం ప్రభురవ్యయः సౌభాగ్యం దేహి పుత్రాన్ చ సర్వాన్ కామాన్ చ దేహి మే. ఓం దీపత్పరబ్రహ్మస్వరూపం సంకల్పం మమ ఉపాత్త సమస్త దురితక్షయద్వారా శ్రీవారాహి దేవతా ప్రీత్యర్థం సర్వేషాం గోత్రోద్భవానాం జీవానాం క్షేమ స్థైర్య విజయ అభయ ఆయురారోగ్య ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థ కామ మోక్ష చతుర్విధ పురుషార్థ ఫల సిద్ధ్యర్థం ధనధాన్య సమృద్ధ్యర్థం ఇష్టకామ్యార్థ సిద్ధ్యర్థం అస్మిన్ దేశే గోవధ నిషేధార్థం గో సంరక్షణార్థం సకల లోక కళ్యాణార్థం వేద సంప్రదాయాభివృద్ధ్యర్థం ధన కనక వస్తు వాహనాది సమృద్ధ్యర్థం సర్వతోముఖాభివృద్ధ్యర్థం మహాకాళీ మహాలక్ష్మి మహాసరస్వతి స్వరూప వారాహి దేవతాం ఉద్దిశ్య యావత్ శక్తి ధ్యాన వాహనాది పూజాం కరిష్యే. आदौ निर्विघ्न परिसमाप्त्यर्थं श्री महागणपति पूजां करिष्ये. सुमुखैक्षकदन्तच्च कपिलो गजकर्णकः लम्बोदरच्च विकटो विघ्नराजा गणाधिपा धूमकेतुर्गणाध्यक्ष कालचन्द्रो गजानन वक्रतुण्ड हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा पूजादि सर्वकार्येषु विघ्नस्तस्य न जायते. ॐ श्री महागणपति प्रसादं शिरसा गृह्णामि. कस्तूरी कुङ्कुमैर्युक्तं घनसारविमिश्रितं मलयाचलसम्भूतं चन्दनं प्रतिगृह्यताम्. श्रीवाराही देव्यै नमः. गन्धं धारयामि. हरिद्रा कुङ्कुमादि सुगन्धद्रव्यान् समर्पयामि. पुष्पं महावरुणं तुरीयावनसम्भूतं नानागुणमनोहरम् आनन्दसौरभं पुष्पं गृह्यतां परदेवतां. श्रीवाराही देवता नमः. पुष्पाभरणानि समर्पयामि. ॐ श्रीवाराही देवतामुद्दिश्य अथ अङ्गपूजप्रारम्भः. ॐ श्रीवाराह्यै नमः. पादौ पूजयामि. भक्तोपद्रवनाशिन्यै नमः. गुल्फौ पूजयामि. पीठात्मकायै नमः. जानुडी पूजयामि. उन्मत्तभैरवाङ्कस्तायै नमः. ऊरुं पूजयामि. सिंहवाहनायै नमः. कटिं पूजयामि. नीलास्यायै नमः. नाभिं पूजयामि. पञ्चम्यै नमः. उदरं पूजयामि. परमेश्वरवल्लभायै नमः. हृदयं पूजयामि. गणस्तनसमोपेतायै नमः. स्तनौ पूजयामि. मुसलधारिण्यै नमः. भुजद्वयं पूजयामि. भक्तानाम् अभयप्रदायै नमः. कण्ठं पूजयामि. क्रोडाननायै नमः. मुखं पूजयामि. सुनासिकायै नमः. नासिकां पूजयामि. कपिललोचनायै नमः. नेत्रे पूजयामि. चिन्तितार्थप्रदायिन्यै नमः. कर्णौ पूजयामि। अशुभवारिण्यै नमः।
ललाटं पूजयामि वराहवदनायै नमः शिरः पूजयामि शत्रुनाशिन्यै नमः सर्वाण्यङ्गानि पूजयामि इति श्रीवाराहि देवता प्रीत्यर्थम् अथाङ्गपूजा सम्पूर्णम्। ॐ श्रीवाराहि देव्यै नमः। ॐ श्रीवाराहि देवतामुद्दिश्य वाराहि स्तुति। नमोऽस्तु देवी वाराहि जयकारस्वरूपिणी जपित्वा भूमिरूपेण नमो भगवत प्रिये जय क्रोडास्तु वाराहि देवी त्वां च नमाम्यहम्। जय वाराहि विश्वेशी मुख्यवाराहि ते नमः मुख्यवाराहि वन्दे त्वाम् अन्धे अन्दिनि ते नमः सर्वदुष्टप्रदुष्टानां वाक्स्तम्भनकरी नमः नमस्तम्भिनि स्तम्भे त्वां जृम्भे जृम्भिनि ते नमः रुन्दे रुन्दिनि वन्दे त्वां नमो देवी तु मोहिनी स्वभक्तानां हि सर्वेषां सर्वकामप्रदे नमः बाह्वोहस्तम्भकरी वन्दे चित्तस्तम्भिनि ते नमः चक्षुस्तम्भिनि त्वां मुख्या स्तम्भिनि ते नमो नमः जगत्स्तम्भिनि वन्दे त्वां जिह्वास्तम्भनकारिणी स्तम्भनं कुरु शत्रूणां कुरु मे शत्रुनाशनं शीघ्रं वश्यं च कुरुते योग्ने वाचात्मिके नमः तचतुष्टयरूपे त्वां शरणं सर्वदा भजे हुमात्मिके फट्रूपेण जयाद्याननै शिवे देहि मे सकलान् कामान् वाराहि जगदीश्वरी नमस्तुभ्यं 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 नमो नमः। किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विदानुवदक्षितायां किं दुष्करं त्वयि सकृत्स्मृतिमागतायां किं दुर्जयं त्वयि कृतस्तुतिवादपुंसाम्। ॐ श्रीवाराहि देव्यै नमः। ॐ श्रीवाराहि देवता प्रीत्यर्थं द्वादशनामावली प्रारम्भः। ॐ पञ्चम्यै नमः ॐ दण्डनाथायै नमः ॐ सङ्केतायै नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केतायै नमः ॐ वाराह्यै नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञै नमः ॐ इति श्रीवाराहि देवता प्रीत्यर्थं द्वादशनामावली सम्पूर्णम्। ॐ श्रीवाराहि देव्यै नमः। ॐ श्रीवाराहि देवता प्रीत्यर्थं धूपमाग्रापयामि। वनस्पत्युद्भवैः दिव्यैः नानागन्धैः सुसंयुतम् आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्। श्रीवाराहि देव्यै नमः। धूपमाग्रापयामि। दीपं जगच्चक्षुः स्वरूपं च प्राणरक्षणकारणं प्रदीपं शुद्धरूपं च गृह्यतां समयेश्वरी। ॐ श्रीवाराहि देव्यै नमः। दीपं दर्शयामि। नैवेद्यं शर्करामधुसंयुक्तम् आज्यादैव्यादपूरितं गृहाणदेवी नैवेद्यं भक्तो भद्रवनाशिनी। ॐ श्रीवाराहि देव्यै नमः। महानैवेद्यं समर्पयामि।
ॐ श्रीवाराहि देवता प्रीत्यर्थं कर्पूरनीराजनं समानीतं कर्पूरेण समन्वितम्